अस्तु मान्यः पठामः। मङ्गलाचरणं कुरु। ॐ विश्वानिदेव सवितर्तुरितानि वासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मणित्रयम्। नित्रयं स्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतं तत्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य 43 पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे तत्र उग्रं पश्येरं मदवाणिन्धमाश्च इति सूत्रस्य क्षणमेकम्। आम्, तत्र उग्रं पश्यति इति उग्रं पश्यः इति उदाहरणं तु विगतपाठे साधितमासीत्। इरोदकं तेन माद्यति दीप्यते अबिन्धनत्वात् इति इरं महोदय मदो मेघज्योतिः इति उदाहरणं गते पाठे पठितम्। महोदय कृपया स्क्रीन शेयर करोतु महोदय। ओ हा, अस्तु, एकक्षणं। धन्यवादः। दृश्यते वा महोदय? आम् आम् दृश्यते महोदय। तर्हि इरं मदः इति उदाहरणं गते पाठे साधितम्। अत्र निपातनात् शन न भवति इति च उक्तम्। किञ्च पाणिन्धमः इत्यस्य व्युत्पत्तिः उक्ता। पाणयो ध्मायन्ते अस्मिन् इति पाणिन्धमः अध्वा इति। अन्धकाराद्यावृतः अध्वा मार्गः इति पाणिन्धमः इति तत्र शब्दस्य अर्थः भवति इति उक्तम्। तत्र हि सर्पादीनाम् अपनोदनाय पाणयः शब्द्यन्ते इत्युक्तम्। तदनन्तरम् अस्माभिः सूत्रं पठितं प्रियवशे वदः खच्। प्रिय अथवा वश इति कर्मण्युपपदे वदधातोः खच् इति प्रत्ययः भवति। प्रियं वदति इति प्रियं वदः, वशं वदति इति वशं वदः। एतद् उदाहरणद्वयं तत्र अस्माभिः साधितम्। ततः वार्तिकमेकं पठितं गमेः सुपिवाच्यः। तत्र गमः इति सूत्रस्य अपवादवार्तिकम् इति सर्वं विस्तरेण चर्चितम्। तेन संज्ञायां क्रियते, एतेन तु असंज्ञायां गम्यमानायाम् अपि भवतु, एतदर्थं वार्तिकं रचितम्। तत्र खच् प्रत्यय विधायकम्। अतः मितङ्गमः, मितं गच्छति इति अर्थे तत्र मितङ्गमः इति प्रयोगः भवति इति साधितम्। एतावान् विषयः गते पाठे पठितः आसीत्। गते पाठे पठितं विषयमादाय भवतां कापि जिज्ञासा, कोऽपि प्रश्नः यदि, तर्हि भवन्तः
उपस्थापयितुं शक्नुवन्ति। एवञ्च महोदय आम्, महोदय संज्ञायां कृते किं सूत्रमस्ति? एतत् तु असंज्ञायां कृते अस्ति किल? हा हा असंज्ञायाम् अपि सुबन्ते उपपदे गम् धातोः खच् प्रत्ययः भवतु तदर्थमिदम्। संज्ञायाम् इत्यस्य सूत्रम् अपि च उदाहरणमस्ति वा? आमाम् सं आमां गते पाठे अस्माभिः विचारितमासीत् खलु। अत्र पश्यतु, गमश्च इति वक्ष्यमाणसूत्रेण सत्यं। पूर्ववार्तिकेन वा सिद्धः खच् च हा, इत्यनूद्यते। गमिष्य इति सूत्रं वयं दृष्टवन्तः वा? नास्ति किल? कदाचित् मया दर्शितमिति स्मरामि, पुनः एवं वा? अस्तु। अत्र पश्यन्तु, गमश्च अत्र पश्यन्तु, गमेः सुप्युपपदे संज्ञायां विषये खच् प्रत्ययः भवति सुतङ्गमः संज्ञायां, परन्तु असंज्ञायामपि अपेक्षितम्। अतः तत्र गमेः सुपि वाच्यः इति वार्तिकम्। संज्ञायाम् इत्युक्ते नामपदानि एव भवन्ति किल? आम् आम् आम्, केचन नामपदानि। सत्यं अस्तु अस्तु सत्यम्। अस्तु। परन्तु अत्र प्रियं पद अपि तत्र नामपदमपि भवितुम् अर्हति किल? न भवितुम् अर्हति। तत्र अविशेषः भवेदपि नापि भवेत्। ओ एवम् अस्तु। यस्य नाम नास्ति हा हा। सः अपि यदि प्रियं वचनं वदति तर्हि सः प्रियं वदः। तत्र नाटकेषु काचित् पात्रत्वेन श्रूयते प्रियं वदा इति। तस्याः सखी आसीत् खलु शकुन्तलायाः, अथवा कुत्रचित् अस्ति इति स्मरामि, आम् आम् महोदय। शाकुन्तले। शाकुन्तले अभिज्ञानशाकुन्तले अस्ति। तस् शकुन्तलायाः सखी अस्ति प्रियंवदा। आम्, अतः तत्र विशेषः नास्ति। नाम प्रियवशे वदः खच् इत्यत्र संज्ञा असंज्ञा वा एषः विशेषः नास्ति। संज्ञा अस्ति चेदपि शक्यते, संज्ञा नास्ति यः कोऽपि प्रियं वदति सः यः कोऽपि प्रियं वदः भवितुम् अर्हति। तर्हि संज्ञायाम् असंज्ञायां विषयद्वयोः कृते अस्ति चेत् तत्र पुनः वार्तिकं किमर्थं रचितम्? वार्तिकमेतदर्थं यतः प्रियवशे वदः खच् इति सूत्रेण तु केवले प्रियम् अपि च वशम् इति कर्मण्युपपदे एव वदधातोः खच् प्रत्ययः उच्यते। सत्यं सत्यम्। एतत्तु गम् विषये अस्ति हा, किल तत्र? हा एवम् सत्यम्। अस्ति। ततः गम् विषये गम् धातोः खच् उक्तः कर्म तत्र उपपदे सति, परन्तु संज्ञायां गम्यमानायामेव उक्तः गमे गमश्च इत्यनेन सूत्रेण। हा, असंज्ञायां नास्ति इति। असंज्ञायाम् अपि अपेक्षितः खच्, अतः एतद् वार्तिकम् अस्ति इति भावः। हा, संज्ञायां नास्ति, असंज्ञायामेव अस्ति किल तत्र गम् इत्यस्य। हा, तर्हि अन्ततः किं फलितं भवति? द्वाभ्यां सूत्रवार्तिकाभ्यां, सूत्रं नाम गमश्च, वार्तिकं नाम गमेः सुपिवाच्यः, अनयोः द्वयोः अपि सत्तया अन्ततः एषः सिद्धान्तः लभ्यते यत् सुबन्ते उपपदे गम् धातोः खच् संज्ञायामपि भवति असंज्ञायामपि भवति, उभयथा भवति इति भावः। आम् आम् सत्यम्। यथा प्रियं वदः इत्यादिषु तदुक्त। संज्ञायां तु न भवति न, असंज्ञायामेव भवति किल? कुत्र केन? ओ अस्तु अस्तु। प्रियं वद इत्यस्मिन् तु संज्ञायाम् अपि च असंज्ञायां द्वयोः कृते अस्ति। अस्तु। परन्तु गम् कृते एव असंज्ञायां विषये अस्ति तावदेव किल? न तत्रापि तत्र संज्ञायामपि सूत्रेण लब्धम्, ओ अस्तु। असंज्ञायां वार्तिकेन लब्धम्। तर्हि ओ गम् विषये एव अस्तु। हम्म, अन्येषां विषये नास्ति। अस्तु अस्तु, अवगतम् अवगतम्। आचार्य आम् एतद् वार्तिकं गमश्च इति सूत्रतः ददाति चेत् वरं भवति खलु। अत्र प्रियं वसवद कच्चित् सूत्रे एतद् वार्तिकं किमर्थं दत्तम्?
प्रश्नं आम् कदाचित् भाष्ये द्रष्टव्यम् यतः एकक्षणं तत्र पश्यामः गमश्च हा अत्र इतना परन्तु 38 सूत्रमस्ति खच् अत्र अस्ति गमश्च महाभाष्यम् एकवारं पश्यामः अत्र महाभाष्यं नास्ति तर्हि निश्चयेन तत्रैव स्यात् कुत्र प्रियवशे वदः खच् महाभाष्यम् अत्रापि नास्ति तर्हि अन्यत्र एतद् वार्तिकं पठितं स्यात् न परन्तु महोदय यदि गम् विषये अपि तत्र संज्ञायाम् असंज्ञायां भवति सूत्रे एव तत्र योजितुं शक्यते किल प्रियवश गम् वद हा खच् तदेव अतएव सूत्रकारेण तु एकः मार्गः दर्शितः तत्र इदानीं प्रयोगानुसारम् इतोपि अपेक्षा यदि अस्ति तर्हि तद् पूरयन्तु भवन्तः इति आम् कश्चन अवसरः प्रदत्तः तस्य अवसरस्य लाभः अथवा तस्य अवसरस्य पूरणाय सौभाग्यं प्राप्तं वार्तिककारेण अतः तेन प्रयोगः दृष्टः यत् संज्ञाभिन्ने स्थले अपि हस्त्यादीनां मितङ्गमः इत्यादीनि विशेषणानि दृश्यन्ते तत्र तु मितङ्गमः इति नाम नास्ति संज्ञा नास्ति अतः तेषामपि सिद्धिः भवतु एतदर्थम् असंज्ञायां गम्यमानायामपि खच् भवतु इति एतदर्थं तत्र एषः विषयः अर्थः वार्तिकम् आरब्धम् अतः सूत्रे एव न पठितम् इति चेत् तथा पृथक् सूत्रं करणीयं स्यात् परन्तु वयं सूत्र अतएव वार्तिकलक्षणं यदि भवन्तः मनसि स्मरन्ति तर्हि अस्य प्रश्नस्य विषयः इतोपि स्पष्टः भवति किम् अस्ति वार्तिकलक्षणम् उक्तानुक्तदुरुक्तानां चिन्ता यत्र प्रवर्तते तच्छास्त्रं वार्तिकमाहुः वार्तिकज्ञाः विचक्षणाः इति एवमस्ति नाम सूत्रकारेण यः विषयः उक्तः एकं सूत्रकारेण यः विषयः अनुक्तः द्वितीयं सूत्रकारेण यः विषयः दुरुक्तः नाम किञ्चित् उक्तः परन्तु तत्र अवगमने क्लेशः अस्ति किञ्चित् तथा सरलतया विषयः नोक्तः तादृशविषयाणां चिन्ता यस्मिन् वचने प्रवर्तते तद्वचनं खलु वार्तिकम् अतः सूत्रकारेण गम् धातोः खच् नोक्तः असंज्ञायां गम्यमानायाम् अतः सः अनुक्तः विषयः वार्तिकेन पूर्यते इति दृष्टिः करणीया एवं दृष्टिं कुर्मः तदा याः प्रश्नः महोदयया पृष्टं भवत्या यत् सूत्रे एव किमर्थं ग्रहणं न तर्हि तस्य प्रश्नस्य इतोपि स्पष्टतरं समाधानं प्राप्तुं शक्नुमः अपि च उपपदमपि भिद्यते किल तत्रापि भेदः अस्ति तत्र तु प्रियं वद प्रियम् अपि च वश् एते हा अस्तु न तत्तु यदि सूत्रकारः इच्छेत् तर्हि हा हा सूत्रस्य रूपमेव परिवर्तयेत् सत्यं सत्यं एवं खलु तदपि अस्ति आम् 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 अथवा सत्यं पृथक् एकं सूत्रं रचयेत् समीचीनम् अपि च यथा लक्ष्मणन् महोदयेन पृष्टं तदनुसारं तु तत्र वस्तुतः प्रियवशे वदः खच् एकक्षणम् एतस्य उभयथापि तत्र भाष्यं मया न दृष्टम् अथवा अष्टाध्यायी.com जनः एव तत्र भाष्यम् अपडेट् न कृतवान् अस्ति वा अथवा एकवारं पश्यामि गमश्च अत्रापि नास्ति इतः प्रियवशे वदः खच् एतस्यापि भाष्यं नास्ति यदि अत्र विद्यमानानां सूत्राणां केषाञ्चिदपि नास्ति तर्हि अत्र भाष्यम् अपडेट् नास्ति इति मन्तव्यम् नास्ति खलु एकं प्रसिद्धं सूत्रं यथा यथा किम् ऋत्विगदद्रिघ ऋत्विगदद्रिघ सर्वति हा अत्र तु भाष्यं भवत्येव हा अत्र अस्ति तर्हि द्रष्टव्यं महाभाष्ये गमश्चेति वार्तिकं कुत्र पठितं तद् किम् अस्ति
एतत् गमेः सुपि वाच्यः इति वार्तिकं कुत्र पठितं? काशिकामपि एकवारं पश्यामः वा? एकक्षणं गम एतदस्ति वयं किं पठन्तः स्म प्रियवशे वदः खच् काशिकाकारः किं कथयति? हा अत्र अस्ति खलु पश्यन्तु प्रत्ययान्तम् उत्तरार्थं खच् प्रकरणे गमेः सुप्युपसङ्ख्यानम् अत्र अस्ति। हम्म। अस्तु इदानीं जिज्ञासा यदि आरब्धा अस्ति तर्हि वयम् अत्र अन्तं गच्छामः। मम सविधे हार्ड् कापी अस्ति महाभाष्यस्य तत्र न साफ्ट् अपि अस्ति अधुना भवतां पुरतः एव दर्शयामि सूत्रसङ्ख्यां स्मरन्तु 3 to 38 पश्यन्तु भवतां पुरतः एव अनुसन्धानं करोमि एतदर्थं तत्र खच् प्रत्ययप्रकरणस्य अन्तिमसूत्रमस्ति गमश्च अपि च प्रथमं सूत्रमस्ति प्रियवशे वदः खच् प्रायः खच् विधानम् अनन्तरं गम् इत्यस्य योजनमपि इच्छति पाणिनिना तेन कारणेन तत्र अन्ते रचितं प्रायः न जानामि पश्यामि तत्तु अस्तु परन्तु इदानीं यथा महोदयस्य यः प्रश्नः अस्ति खलु तस्य प्रश्नस्य समाधानार्थं आदौ नाम आदौ इदम् अस्माभिः ज्ञातव्यं यत् भाष्ये गमश्च इति गमेः सुपि वाच्यः इति वार्तिकं कुत्र अस्ति तर्हि अस्तु अस्तु 3 to 38 इति अस्ति खलु पश्यन्तु अहं वदामि मम सविधे भाष्यम् अस्ति 3 अत्र स्यात् तृतीयभागे 3 to 38 पश्यामः 3 to 38 3 2 1 3 इतोपि अग्रे गन्तव्यम् 3 2 हा अत्र परन्तु द्वितीयम् आगतं 38 न पृष्ठे गन्तव्यम् किञ्चिदेव पृष्ठे गन्तव्यम् 3 to 30 हा इतोपि पृष्ठे गन्तव्यम् हाँ 49 हाँ 3 to 28 30 अन्ते यस् अस्ति खलु तिष्ठतु इदानीं सर्वं ज्ञास्यते यस् प्रथममेव अस्ति खच् प्रकरणे गमेः सुपि उपसङ्ख्यानं खच् प्रकरणे गमेः सुपि उपसङ्ख्यानं कर्तव्यं मितङ्गमो हस्ति मितङ्गमा हस्तिनी एतानि वार्तिकानि अन्यानि अधुना पठनीयानि सन्ति अस्माभिः विहाय सो विह च खच्चडिद्वाडे च इति अत्र पश्यन्तु यद्यपि भाष्यकारेण तद् पूर्णतया न उक्तं परन्तु अत्र कैयटव्याख्यानम् अथवा नागेशव्याख्यानं द्रष्टव्यं भवति। अरे व्याख्यान ही नहीं है, ऐसा कैसे हो सकता है? अच्छा कदाचित् एवमपि भवति अविशेषात् व्याख्यातारः किमपि न कथयन्ति इत्यपि भवति नाम सरलमेव यत्र किमपि व्याख्यातुं किमपि न भवति तत्र व्याख्याता किमपि न कथयति अग्रे गच्छति तावदेव अतः अत्रापि कैयटादयः किमपि नोक्तवन्तः तर्हि तदेव तर्हि इदानीम् अत्र वार्तिकं दृष्ट्वा एव एतद् ज्ञायते खच् प्रकरणे गमेः सुपि उपसङ्ख्यानम् इति यदुच्यमानं वर्तते तत् किमर्थं यतः गम तत्र कर्मण्युपपदे गम धातोः खच् प्रत्ययः तु गमश्च इत्यनेन सूत्रेणैव सिद्ध्यति खलु तर्हि एतत् वार्तिकं किमर्थं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति कः नियमः तर्हि तत्र स्पष्टं भवति गमश्च इत्यनेन सूत्रेण संज्ञायां विधीयते एतेन सूत्रेण असंज्ञायां गम्यमानायां विधीयते अस्तु महोदयस्य प्रश्नः आसीत् गमश्च इत्यत्र एव एतद् वार्तिकं किमर्थं न पठितं प्रियवशे वदः खचित् तत्र किमर्थं पठितं तस्य प्रथमम् उत्तरं तु महाभाष्यकारेणापि एतद् वार्तिकम् अत्रैव पठितमस्ति तत्र न पठितमस्ति किमर्थं यतः सद्यः एव खच् अत्र आरब्धः वर्तते गमश्च इति सूत्रं व्याख्यातं वा न वा इति अन्तिमं सूत्रम् उक्तवती खलु महोदय भवती आं महोदय 3 to यस् 47 अस्ति इदानीम् आगच्छतु 3 to 47 वा
तर्हि अत्र पश्यतु 3 to 47 इति सूत्रमेव न व्याख्यातमस्ति। पश्यतु 3 टु किमर्थम्? तद् वदामि 3 to 38 अस्ति खलु अत्र महाभाष्यकारेण सूत्रं व्याख्यातं। तदनन्तरं साक्षात् 3 to 48 तत्र वयं भवती अधुनैव उक्तवती यत् गमश्च इति 3 to 47 अस्ति, परन्तु प्रियवशे वदः खच् एतदनन्तरं मध्ये यानि 7 8 सूत्राणि सन्ति, एतेषु एकमपि सूत्रं महाभाष्यकारेण न व्याख्यातं वर्तते। साक्षात् सः 48 सूत्रं व्याख्यातवान्, अन्तात्यन्तात् धदूरपारसर्वानन्तेषु डः। ड प्रत्ययस्य विधानं हा, तत्र तत् आरब्धम्। किमर्थं न सः मध्यवर्तीनि सूत्राणि व्याख्यातवान् इति चेत् अविशेषात्, तत्र कोऽपि विशेषः नास्ति। गमश्च इति सूत्रे अपि कोऽपि विशेषः नास्ति, अतः तत् सूत्रं सः न व्याख्यातवान्। अतः गमश्च इति सूत्रमपि न व्याख्यातम्, अतः महाभाष्यकारेण अपेक्षितानि खच् सम्बन्धीनि सर्वाणि वार्तिकानि प्रियवशवदः खच् इत्यत्र एव पठितानि। आम्, अत्र पठितानि वार्तिकानि इदानीं पुरस्कृत्य वयं तत्र व्याख्यानं कुर्मः। किं व्याख्यानं कुर्मः? यत् एतद् वार्तिकं किमर्थम् अपेक्षितम् इति चेत् तदा यदा अष्टाध्यायीक्रमेण वयं पठन्तः अग्रे गच्छामः तदा पश्यामः, अरे गमश्च इति तु सूत्रमस्ति, परन्तु तत् संज्ञायां गम्यमानायाम् अस्ति, तर्हि एतस्य वार्तिकस्य किं प्रयोजनम् इति चेत् सिद्धे सति आरभ्यमाणः विधिनियमाय भवति। स च कः नियमः इति चेत् प्रकृते असंज्ञायां गम्यमानायामेव तत्र गम्यमानायाम् अपि खच् भवतु, तदर्थमिदं वार्तिकम् अस्ति इति भावः। एवं मूलतः प्रश्नस्य समाधानार्थं मूलग्रन्थः द्रष्टव्यः भवति। कौमुदी मूलग्रन्थः नास्ति, काशिकापि मूलग्रन्थः नास्ति। मूलग्रन्थाः भवन्ति मुनित्रयस्य वचनभूताः एते। सम्यक् आम् महोदय, आम्। जी जी, लक्ष्मणन् जी, भवतः प्रश्नस्य उत्तरमपि प्राप्तम्। प्राप्तः, परन्तु एतावत् पर्यन्तं वयं न जानीमः गमश्च इति सूत्रमस्ति, तत्र संज्ञायाम् एव कच् प्रत्ययः भवति इति एतावत् पर्यन्तं वयं न जानीमः। तदेव भवान् न जानाति खलु, अतः एव तद् आचार्यः ज्ञापयति अथवा छात्रस्य प्रश्नानुरोधेन ज्ञापयति। भवतां प्रश्नः अधुना तु न भवति स्म, परन्तु भवतां प्रश्नः तदा भवति स्म यदा वयं कौमुद्यां गमश्च इति सूत्रं पठामः स्म। अस्तु आचार्य। तदापि सः प्रश्नः तदा भवति स्म यदि प्रियवशे वदः खचित्यत्र पठितं वार्तिकं भवतां स्मरणे भवति स्म। एवं खलु? तर्हि यदि तु स्मरणे भवति स्म तदा भवन्तः झटिति पृच्छन्ति, महोदय तत्र वार्तिकं पठितं खलु, अत्र किमर्थं? तदा तत्र उत्तरं लभ्यते स्म। अतः एतादृशी जिज्ञासा अग्रे अध्येतुः भविष्यति। अत्र यदि वार्तिकं पठामः, खच् प्रकरणे गमेः सुपि वाच्यः, नाम गमेः सुपि वाच्यः इति वार्तिकं पठामः, उदाहरणमपि ददामि। तर्हि गमश्च इति सूत्रं पठन् यदा छात्रः गमिष्यति तदा सः प्रियवशे वदः खच् इत्यत्र पठितं वार्तिकं स्मृत्वा अवश्यं प्रश्नं करिष्यति, भोः एतत् कार्यं तु वार्तिकेनैव सिद्धम्, अतः अस्य सूत्रस्य का वा अपेक्षा? अतः तस्य प्रश्नस्य अधुनैव यथोद्देशपक्षमाश्रित्य भट्टोजिदीक्षितः आदौ एव स्पष्टतां कृतवान्। किम्? अत्र पश्यन्तु, असंज्ञार्थमिदम्। तर्हि इदानीम् अत्र यः पाठयन्नस्ति मादृशः जनः, तेन असंज्ञार्थमिदम् इति पङ्क्तिः यदा बोधनीया, तर्हि तेन सर्वः अपि विषयः अत्र बोधनीयः भवति। किं भोः, एवं गमश्च इति सूत्रम् आगमिष्यति, तेन संज्ञायां गम्यमानायामेव गमेः खच् वक्ष्यते, परन्तु असंज्ञायामपि भवतु, तदर्थमिदं वार्तिकं भवति। अतः तदेव केचन विषयाः यथोद्देशपक्षमाश्रित्य पठ्यन्ते, केचन च विषयाः कार्यकारपक्षम् आश्रित्य पठ्यन्ते। एवं खलु महोदय? स्पष्टं वा?
आमाचार्य आम् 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 अग्रे गच्छतु। इति अस्ति विषयः। अपि च तत्र तु संज्ञायामिति गतसूत्रादनुवर्तते प्रायः। अत्र पश्यन्तु, संज्ञायां भृतृवृद्धिधारिसहितपदमः अतः अस्तु। आम्, ततः अग्रे इदानीं पश्यामः। अस्माकं क्रमे इदानीं तत्र चतुश्चत्वारिंशस्य पाठस्य आरम्भः च भवति। एकक्षणम्। अस्तु, वार्तिकमग्रे अस्ति मान्यः। विहायसो विह इति वाच्यम् इति। तर्हि अस्य वार्तिकस्य अर्थः आदौ अवगन्तव्यः। कश्चन शब्दः वर्तते विहायस्। एषः शब्दः तत्र आकाशवाचकः भवति। आम्, तत्रापि विहायः, विहायसि, विहायांसि, एवं खलु। एवं रीत्या रूपाणि भवन्ति। शब्दकल्पद्रुमे तु एतत् नपुंसकलिङ्गे अपि दृश्यते, पुंलिङ्गे अपि दृश्यते। विहायः, विहाय, यथा मनस् शब्दः भवति खलु, तद्वत् विहायस् इति शब्दः आकाशार्थे भवति। तर्हि वार्तिकस्य कः अर्थः? यत् विहायसः षष्ठी अस्ति, अर्थात् विहायसः स्थाने कः भवति इति चेत् विह इति अकारान्तः आदेशः भवति इति वाच्यम्। एवं रीत्या वक्तव्यम् इति अस्ति। सम्यक्। अपि च गतवार्तिकात् गमः प्रसङ्गः अस्ति अत्र मान्यः। गमेः इति अत्र आगच्छेत्। तर्हि तत्र गतवार्तिकात् गमेः अपि च सुपि इति सर्वं स्वीकर्तव्यं। सूत्रात् खचः अपि स्वीकारः भविष्यति, तदपि स्वीकरणीयम्। अतः प्रकृते वार्तिकस्य अर्थः कः भविष्यति? विहायस् इति उपपदे सति गम धातोः खच् प्रत्ययः भवति, परन्तु विहायस् एतस्य स्थाने विह इति आदेशः अपि भवति इति। एवम् अत्र आहत्य अर्थः अस्माभिः अवगन्तव्यः। पुनः वदामि, विहायस् इति कर्मण्युपपदे गम धातोः खच् प्रत्ययः भवति, परन्तु अपि च विहायस् एतस्य स्थाने विह इति आदेशः भवति। अर्थः स्पष्टः खलु? आं महोदय, स्पष्टः अस्ति। आम्। इदानीमत्र अन्यः अपि कश्चन विशेषः उच्यते। अग्रिमं वार्तिकम् अस्ति। खच्च डिद्वा वाच्यः, नाम विहायस् इति उपपदे गम धातोः यः खच् प्रत्ययः विधीयते खलु, तस्मिन् डित्वम् अतिदेष्टव्यम् इति भावः। अर्थात् डिद्वद् भावस्य अतिदेशः करणीयः। नाम खच् डित् नास्ति, तथापि सः डित् क्रियते किञ्चन प्रयोजनं पुरस्कृत्य। तर्हि स्थितिः का जाता? विहायस् अम्, अम् नाम प्रत्ययः, तस्य सुबोधातुप्रातिपदिकत्वेन लुक् भवत्येव, भवन्तः जानन्ति एव। विहायस् गम् खच्, खचः अवशिष्यते,
खकारस्य लशक्वतद्धिते इत्यनेन चकारस्य हलन्त्यम् इत्यनेन स च डित् भवति। अतः तत्र विहायस् गम् अ इति स्थितिः जाता खलु। विहायसो विह इति वाच्यमित्यनेन विहादेशः अपि अवगन्तव्यः। विह गम् अ, इदानीम् एषः अ अर्थात् खच् डित् अस्ति। अतः अस्य डित्वस्य फलं भवति टेः एतस्य सूत्रस्य प्रवृत्तिः। अष्टाध्याय्यां टेः इति सूत्रद्वयं भवति। तत्र एकं यत् सूत्रं येन डिति परतः टेः लोपः क्रियते तेन टेः इति सूत्रेण अत्र प्रवृत्तिः क्रियते। अतः गम् इति धातौ यः टिः अस्ति, कः अस्ति? अम्, तस्य टिभागस्य लोपः क्रियते। अतः विह ग अ, विहग। एकक्षणं कोऽपि प्रविशति कक्षायां। हा, विह ग अ, विहग, एवं खलु। अतः विहग इति स्थिते इदानीं किं भवति? अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः भवति विह एतस्य। मिदचोन्त्यात् परः इत्यनेन तस्य अन्त्यावयवः सः भवति। अतः विह म गः, मकारस्य अनुस्वारः, अनुस्वारस्य परसवर्णः। विहङ्ग, विहङ्ग, ततः विभक्तिकार्ये कृते विहङ्गः इति प्रयोगः सिद्धः भवति। एवं खलु? स्पष्टं खलु? विहङ्गः आम् इति आम् एकः प्रयोगः। डित्वात् तत्र टेः इति आम् सूत्रस्य उपयोगस्य कृते डित्वं आम् कृतवती आम् वा? आम्। अस्तु। पक्षी इत्यर्थः भवति। खगः, पक्षी, बर्ड्। प्रयोगः विहङ्गमः इत्यपि श्रूयते। महोदय डित्वा इति उक्तं, वा इत्यनेन विकल्पः रूपः अपि भवति वा? तदेव तदेव वदन्नस्मि। नाम खच् विकल्पेन डित् भवति। तर्हि यस्मिन् पक्षे डित्वं नास्ति, कस्य? खचः, तस्मिन् पक्षे तत्र क्षन्तव्य टेः इत्यस्यापि प्रवृत्तिः न भवति। गम् इत्यत्र अम् इति न लुप्यते। अतः गम् तथैव तिष्ठति, गम् अगम, मुमागमादिकं कृत्वा विहङ्गमः इति शब्दः सिद्धः भवति। एवं खलु? स्पष्टं वा? तर्हि विहङ्गः विहङ्गमः इति पक्षी अर्थे स्तः वा? द्वे सत्यं शब्द, सत्यं सत्यं, शब्दद्वयमपि पक्षार्थः। द्वौ शब्दौ, क्षम्यतां। आम् आम् विहङ्गः विहङ्गमः पुल्लिङ्गशब्दः एव भवन्ति किल? आम् आम् आम्, अस्तु, विहङ्गमः। पुल्लिङ्गे एव पक्षी अस्तु अस्तु महोदय। तथा अस्ति। परन्तु एकः प्रयोगः अन्यः अपि सिद्ध्यति मान्यः। कः? विहगः इत्यपि सिद्ध्यति। सः एतेन न दर्शितः। काशिकां पश्यामः एकवारं। काशिका काशिका काशिका, कुत्र? अत्रैव खलु। विहङ्गे गच्छति विहगः भवति वा? पश्यन्तु, डे च विहायसो विहादेशः वक्तव्यः। आम् विहगः। सत्यम्। एकक्षणम् एकक्षणं भाष्यं गच्छामः। खच् प्रकरणगमस्य उपसंख्यानं विहायसो विह इति खचडितु। यस्, एतत् फॉरगेट, फॉरगॉट दीक्षिता, पकड़ा गया आम् दीक्षित। दीक्षित पकड़ा गया। तो अब अतएव जो बोलते हैं कि एक कौमुदी पकड़ो और पूरा व्याकरण हो गया, नहीं, ऐसा नहीं है। कौमुदी में बहुत सी चीजें छूट गई हैं। एक क्षण, कदाचित् अग्रे उक्तवान् स्यात् वा इति। अहमधुना प्रवचनं तु यच्छन्नस्मि, परन्तु पश्चात् पश्यामि चेत कि मेरे ही मुंह पर आकर के तमाचा लग गया, टपाक।
भुजङ्गः किञ्चिदग्रे दृष्ट्वा गच्छामः द्विषत्परयोस्तापेः खचिहरस्वः नास्ति नास्ति। अपि च पाठभेद का जहां तक प्रश्न है तदर्थं तर्हि अत्र पश्यन्तु पाठभेदं सिद्धान्तकौमुदी यस नास्ति। ऐसे पकड़ा जाता है कभी कभार वन में सिंह भी। अस्तु अस्तु। आ, विहगः इत्यपि शब्दः अस्ति भाष्ये च वार्तिकम् अस्ति अत्र पश्यन्तु। विहगः कथं भवति महोदय? तदेव तत्तु क्लेशः एव नास्ति परन्तु अत्र एतत् पश्यन्तु भाष्यं डे च डे च विहायसो विह इत्ययमादेशः वक्तव्यः। हा न न न न न न उक्तं स्यात् एतत् दीक्षितेन प्रायः प्रायः डप् प्रकरणे उक्तं स्यात् डप् प्रत्ययस्य विषये उक्तवान् स्यात् एषः निश्चयेन। अतः समग्रां कौमुदीम् अपरिशील्य वक्तुं न शक्यते। अत्र प्रयोगद्वयमेव किमर्थम् उक्तवान् इति चेत् तत्र खचः प्रसङ्गः अस्ति डप् प्रत्ययस्य प्रसङ्गः नास्ति। अतः निश्चयेन डप् प्रत्ययसन्दर्भे दीक्षितः एतदुक्तवान् स्याद् वा इति अहम् आशङ्के। तदर्थम् अत्यन्तात्यन्ताद्वर इति सूत्रमेकवारं पश्यामः कौमुद्याम्। अतः झटिति आक्षेपः न करणीयः कदापि इति एकक्षणम्। संज्ञायां हाँ अत्यंतादेन सर्वन्तेषु डः सिद्धांत कौमुदी को देखते हैं। अंतं गच्छति यस ये देखो अस्ति खलु विहगः अग्रे आगमिष्यति तर्हि तु चिन्ता एव त्यक्तव्या अग्रे आगमिष्यति। डप् प्रकरणे प्रथमं आम् आम् सूत्रमस्ति आम् डप् आम्। प्रकरणे सम्यक् सम्यक् दीक्षित महोदय क्षन्तव्यः यत यतोहि तत् दीक्षितस्य तर्हि युक्तिं वदामि अहं। का युक्तिः अस्ति अधुना खचः यथा एषः तु प्रक्रियाग्रन्थः खलु अधुना खचः प्रसङ्गः चलति अतः सः अधुना खचमाश्रित्य एव मुख्यानि कार्याणि वदन् अस्ति। डप् प्रत्ययस्य प्रसङ्गः यदा भविष्यति तदा एव तत्र गत्वा वदिष्यति। आम् किञ्चित् गौरवं तु भविष्यति। किं गौरवं यदि तत्रैव पठति तर्हि तु केवलं डेच इत्येव वक्तव्यं स्यात्। अत्र पठति चेत् तर्हि विहायसो विहादेशः इति पूर्वं वार्तिके यद् उक्तमस्ति तदपि अत्र योजनीयं भविष्यति। अस्तु चिन्ता नास्ति एतदग्रे आगमिष्यति। परन्तु तत्र यदि डेच इति वार्तिकं वदेत् कुत्र प्रियवशे वदः कचित् तर्हि डप् प्रत्ययविधानम् अपि तत्रैव वक्तव्यं स्यात्। अतः सत्यं सत्यं। सम्यगेव दीक्षितेन अतीव विचिन्त्यैव प्रवृत्तमस्ति। परन्तु एकं वदामि कौमुद्यां सन्ति तादृशाः विषयाः मया दृष्टाः सन्ति ये न उक्ताः वर्तन्ते। उदाहरणाय उद्धर्तुकामः कर्तुकामः सन्तु मुनोः कामे एतादृशाः प्रयोगाः कौमुद्यां न चर्चिताः वर्तन्ते। कौमुद्याः या व्याख्या अस्ति प्रौढमनोरमा तत्र चर्चिताः वर्तन्ते कौमुद्यां न सन्ति। तादृशाः बहवः विषयाः सन्ति कदाचित् आगते काले वदिष्यामि। परन्तु अस्तु सद्यः मम यः भ्रमः जातः सः भ्रमः दूरे जातः। यद्यपि पठिताः सन्ति एते विषयाः अनेकवारं पाठिताः अपि सन्ति तथापि विस्मरणं तु स्वाभाविकं खलु। अस्तु अतः तत्र पक्षिविशेषे शब्दद्वय त्रयं शब्दत्रयं त्रयं विहङ्गः विहङ्गः विहङ्गमः विहङ्गमः विहगः। विहगः इति। अस्तु उत्तमं। महोदय एकः अन्ते वदामि एकः रिक्वेस्ट् अस्ति वदामि अन्ते वदामि। अस्तु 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 अग्रे पश्यन्तु भुजङ्गः भुजङ्गमः इत्यपि भवति। अरे भैया ये भुजंगमः कैसे साधित कर लिया इन्होंने। हाँ अस्तु अस्तु गमेः सुपिवाच्यः इत्यनेन खच्च तु एतेनैव भविष्यति गमेः सुपिवाच्यः अत्र अस्ति खलु विहङ्गमः इत्यत्रापि खच् केन गमेः सुपिवाच्यः इत्यनेन विहङ्गमः इत्यत्रापि खच् केन गमेः सुपिवाच्यः इत्यनेन एव एवं खलु यथा गमेः सुपिवाच्य इत्यस्य वार्तिकस्य कः अर्थः सुबन्ते कर्मण्युपपदे कि कर्मभूत जो सुबंत उपपद है उसके उपपद रहते हुए सु किसी गम धातु से खच प्रत्यय होता है।
अतः विहाय सोविह इति वाच्यम् इत्यनेन तु किं कृतं? केवलं विहाय सेतस्य स्थाने विहादेशः। खच्चडिद्वा वाच्य इत्यनेन किं कृतं? केवलं खचि विकल्पेन डित्वारोपः कृत्वा कृतः। भुजङ्गः इत्यत्रापि खच् गमेः खच् भविष्यति, परन्तु गमेः सोऽपि वाच्य इत्यनेन, एवं खलु? तर्हि अत्र कथं व्युत्पत्तिः इति चेत् भुजैर्गच्छति। यद्यपि भुजाः न भवन्ति सर्पस्य विशेषणमस्ति एतत् किं भुजङ्गः भुजङ्गमः इति। हम्म? आ, परन्तु तस्य भुजा नाम तद् इदानीम् आङ्ग्लभाषायां किम् उच्येत न जानामि। आ, जिस इंद्रिय विशेष के सहारे से सांप रेंगता है, सर्पणम करोति, तस्य शरीरे इन्द्रिय विशेषः भवति, एकं विशिष्टम् इन्द्रियं भवति चर्मणः अधः एव, तद्बलेन सः अग्रे अग्रे सर्पणं करोति, एवं रौण्ड् रौण्ड्। शोल्डर् एव खलु महोदय? शोल्डर् वा? भुजङ्गः न न, सर्पस्य शोल्डर् न भवति खलु। शोल्डर् अन्यपदम् अन्य शोल्डर् अर्थात् पर्यायपदमपि अस्ति वा अत्र? भुजङ्गः भुजङ्ग अर्थात् सर्पः। हरि ओम्। अस्तु महोदय। हा, अहं किं वदामि, अत्र व्युत्पत्तिः उच्यते। का व्युत्पत्तिः उच्यते? भुजैः गच्छति इति भुजङ्गः। अन्यत् तु भवन्तः जानन्ति एव। अपि च भुजैः भु गच्छति इति भुजङ्गमः इत्यपि भविष्यति। यद्यपि भुजगः अपि अस्ति वा महोदय? हा, भुजगः इत्यपि अस्ति तत्र। तदेव खच्च डिद्वा वाच्यः इति अस्तु, वार्तिकेनैव खचः विकल्पेन डित्वम्। हा तत्तु भुजङ्गः भुजङ्गः भुजङ्गमः, भुजङ्गमः, हा हा हा। तर्हि भुजगः अपि अस्ति वा इति मम प्रश्नः। हा हा, एकक्षणं। भुजग, यथा विहगः इति अस्ति तत्र भुजगः भुजैः गच्छति। हा, तर्हि तत्र डे च इत्यनेन किम् उक्तमासीत्? अत्र भाष्ये अस्ति वा इति पश्यामः। डे च विहगः प्रियवश, अत्र तु एकमेव दत्तम्। तर्हि भुजैः गच्छति तत्प्रकरणे, हा, अत्र अस्ति किमपि सर्वत्र पन्नगयोरुपसङ्ख्यानं पन्नगः उरगः सुगः दुर्गः डप्रकरणे अन्येष्वपि दृश्यते। डप्रकरणे अन्येषु भवति इति तच्च अत्यन्त प्रायः एतेनैव चिन्तयामि अहम्। काशिकाकारः किं कथयति तदपि पश्यामः एकवारम्। तत्र प्रियवशे वदः खच् इत्यत्र, प्रियवशे वदः खच् कुत्र गतम्? हा, अत्र काशिकायां न, अत्र विहगः इत्येव उक्तम्। भुजगः अपि सिद्ध्यति, परन्तु डे च इत्यनेन न सिद्ध्यति। हा, एतं यदि पश्यामि अहं, कः कल्पद्रुमकारः सः कथयति भुजं वक्रं गच्छति, तसः भुजशब्दस्य वक्रार्थं स्वीकृतवान्। 3:38 3:38 सूत्रं किम् अस्ति? एतदेव अस्ति खलु, प्रियवशवदः। गमस्य 3 to 30 यथा हा, एतदेव प्रियवश। तत्र सः कथयति खच्च डिद्वाच्यः इति वार्तिकोक्तेः डित् नहीं। देखो, शब्दकल्पद्रुम में गलती लिखी है, मिस्टेक अस्ति तत्र। सः किं वदति? खच्च डिद्वाच्यः, कि खच्च जो है वो डित् होता है। अगर खच् डित् होता है, चलो मान लिया डित् होता है, उससे तो भुजंगः और यतः खचि परतः तु मुमागमः भविष्यति खलु। तदा तु भुजंगः भुजंगमः इति रूपद्वयं, विहङ्गः विहङ्गमः इति वत् भविष्यति। भुजगः इति रूपं यदि साधनीयं तर्हि तु तत्र गम् धातोः डप्रत्ययः एव साक्षात् वक्तव्यः, एवं खलु? आं महोदय, परन्तु अस्य अपि अपि शब्दस्य शब्दकल्पद्रुमं यदि भवन्तः पश्यन्तः सन्ति, एकक्षणम् अत्रैव दर्शयामि, स्पष्टता भविष्यति।
अ, ओ अमरकोशः, अत्र भुजगः इति शब्दः अस्ति, पश्यन्तु। शब्दकल्पद्रुमकारं पश्यन्तु, अत्र पश्यन्तु, एष किं वदति, भुजं वक्रं गच्छति, सम्यक्, ततः किं कथयति, गम डः, डप् प्रत्ययः एतेन सूत्रेण भवति इति वदति। एतत् सूत्रं किम् अस्ति, प्रियवशे वदः खच्। दोषाय अस्ति न किल? न न न, कथयति अग्रे गति इत्यत्र, अर्थात अस्मिन् सूत्रे खच्च डिद्वाच्यः इति वार्तिकोक्तेः डित्, कि भैया इस वार्तिक से जो है वो डित् हो जाता है, फिर कथ ततः किं कथयति, ततः टिलोपः, अस्तु, गम एतस्य टी टेः लोपः कृतः, परन्तु महान् पुरुषः एतदपि वद यत् भुजग इत्यत्र भुजग इत्यत्र अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुम् कथं वारणीयः? पकड़ रहे हैं ना आप इसकी गलती को? कुत्र गच्छति? तत्र खित्वात् मुं भवति किल? भवति खलु, तदेव वदन्नस्मि। अतः एतावत्तु उक्तवान्, किमपि किमपि तत्र भुजङ्गः भुजङ्गमः इति प्रयोगद्वयं दृष्टवान्, उक्त्वा ततः कथयति टिलोपः, अस्तु, तावत्पर्यन्तं तु सम्यक्, परन्तु इदानीं अत्र मुमः निवृत्तिः कुतः, एषः अस्ति खलु विषयः। मुं तु अत्र भवेदेव, अतः अत्र वस्तुतः भुज इति उपपदे सति गम धातोः डप् प्रत्ययः अन्वेष्टव्यः यदि भवति सम्यक्, अन्यथा बहुलम् इति उपायः तु अस्ति एव। कः? कृतो बहुलम्, बहुलग्रहणसामर्थ्यात् गम धातोः डप् प्रत्ययः, टेः इत्यनेन टिलोपः, भुजगः इति रूपं सिद्धं, तावदेव। तदपि अस्ति, परन्तु सूत्रे किमर्थं न उक्तम् इति अपि अस्ति जिज्ञासा। सूत्रे यतोहि विहगः इति उक्तं, भुजगः अपि समानसिद्धिः भवति किल, तत् समानकारणम्। हाँ, एकवारम् एतं पश्यामः, कल्पद्रुमकारः किञ्चित् सम्यक् लिखन् अस्ति, सः कथयति विहाय सा गच्छति, गम ड अग्रे कथयति नि, नाम निपात्यते, प्रायः निपातनम् इति चिन्तयामि, विहग इति नाम बहुलग्रहणसामर्थ्यात् डप् प्रत्ययः वक्तव्यः, अथवा एकं वदामि वा, डप् प्रत्ययः कुत्र कुत्र विहितः, एकक्षणं, गमेर् जनेर्डः, सप्तम्यां जनेर्डः इत्यपि एकं सूत्रमस्ति, पश्यन्तु, तत्र अन्येष्वपि दृश्यते इति प्रायः वार्तिकम् अहं कदाचित् दृष्टवान्, जनेर्डः, न सद्यः अत्र तु न दृश्यते, सप्तम्यां जनेर्डः, सप्तम्यभवनधातुर्डप् प्रत्ययः भवति, सिद्धान्तकौमुदीकारः किं कथयति, यावत् ह्रस्वः अग्रे पञ्चम्यामजातौ उपसर्गे संज्ञानौ करण, अन्येष्वपि दृश्यते, यस् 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 यस्, किं कथयति, अन्येष्वपि उपदेषु कारकेषु जनेर् डप् प्रत्ययः भवति, परन्तु जन् धातोः एव कथयन् अस्ति एषः, तर्हि एकं करणीयम्, अन्ततः तदेव किं, कृतो बहुलं, तथापि एकवारं डः को एक बार फिर से ट्रेस कर लेते हैं, एतदपि नास्ति एतदपि नास्ति, उर्सोलोपशने अत्रापि नास्ति, जनेर्डः इत्यत्रापि नास्ति, तस्मिन् इत्यादि सहसा नै नास्ति नास्ति, अन्ततः एषः एव निर्णयः, कृतो बहुलम् इति सिद्धान्तः अस्माभिः श्रुतः आसीत्, भवन्तः स्मरेयुः, कृत्यप्रकरणे, तं सिद्धान्तं पुरस्कृत्य तत्र किमस्ति, भुज इति उपपदे गम धातोः डक् प्रत्ययः बहुलत्वेन ग्राह्यः, यतः विहगः इति प्रयोगः तु श्रूये, क्षन्तव्यं, सर्पार्थे न न न न, मया तु अपरमेव किमपि निष्कासितम् अस्ति, भुजगः भुजग, भुजगः भुजग इति प्रयोगः तु प्रसिद्धः श्रूयते एव खलु, एवं खलु, गच्छति गमेः डः इत्येव वदति वाचस्पत्यकारः अपि, परन्तु तत्र अ, कल्पद्रुमकारः तु गडबड कृतवान् अस्ति, तत्तु साक्षादेव दृश्यते, तेन तर्हि मुमः आगमः यः न भवति तस्य अपि उपायः वक्तव्यः, परन्तु तन्न सः उक्तवान्, अतः वयम् अन्ततः अत्र एतमेव निर्णयं स्वीकुर्मः यत् प्रकृते डप् प्रत्ययः बहुलग्रहणसामर्थ्यात् ग्राह्यः। अस्तु वा? अनुसन्धानात्मकाः विषयाः भवन्ति एतादृशाः, किं वदन्ति?
तत्र भुजङ्गः इत्यस्मिन् मुमागमः तु अस्ति एव किल महोदय? अस्ति तत्र अस्ति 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 भुजङ्गः अस्ति। भुजङ्गमः इति साक्षात् तथैव यथा विहङ्गः विहङ्गमः। सत्यं सत्यम्। अपि च अस्य मया विग्रहः कथम्, अत्र विग्रहः वक्तव्यः विहाय सा गच्छति। यद्यपि गमेः सुपिवाच्यः इत्यनेन गम् धातु नाम अत्र एषः कर्मणः निर्बन्धः नास्ति, गमेः सुपिवाच्यः इत्यपि स्मरन्तु। उपपदं कर्मभूतमेव अपेक्षितम् इति निर्बन्धः नास्ति। हा, कर्मणि उपपदम् अतः अस्ति। विहाय सा गच्छति नाम तृतीया विभक्त्या। आकाशमार्गेण गच्छति यः सः विहङ्गमः। भुजैः गच्छति नाम सर्पणार्थम् इन्द्रियविशेषं प्रयुज्य गच्छति इति यः सः भुजङ्गः अथवा भुजङ्गमः इत्यपि अत्र बुद्धिः करणीया। सम्यक् वा महोदय, महोदयाः अवगम्यते? आम् आं महोदय, अवगम्यते। अस्तु महोदय, भवती वदतु किं वदन्ती आसीत्? नास्ति तदेव अस्ति। तत्र द्वितीयाविभक्ति उपपदम् इति अपेक्षा नास्ति, तृतीया विभक्ति अपि भवितुम् अर्हति। तत्सत्यं, पाठान्ते किमपि वदिष्यामि इति। आम् आं सत्यं। तत्र किम् अस्ति इत्युक्ते पूर्वमपि मम मम मनसि आगतं परन्तु विस्मृतवती। तत्र प्रकरणस्य आरब्धं अभवत् किल कच् प्रत्ययस्य। तत्र कति सूत्राणि सन्ति? 10 सूत्राणि सन्ति प्रायः। आम् एकवारं कक्षायाः पूर्वं तत्र तेषां पठनं यदि भवति तत्र मनसि तिष्ठति सूत्राणामपि च वार्तिकानां पारायणं यदि कुर्मः तर्हि तत्र कक्षायाः पूर्वं अवश्यं महोदय करिष्यामः। हा यदि कक्षाद्वये भवान् करोति तस्मात् अनन्तरं वयम् अनुवर्तयामः इति मम चिन्तनम् अस्तु अस्ति। अस्तु अवश्यम्, अग्रिमपाठे आरम्भे एव कृपया स्मारयतु हा, अवश्यम्। अतः यतोहि तत्र सूत्रमपि च वार्तिकम् द्विवारं पठामः तत्र मनसि तिष्ठति, नो चेत् प्रकरणं विस्मरामः इति एव मम विवक्षा अस्ति। सत्यं सत्यं तथा भवति। अवश्यम् अग्रिमे कालांशे वयं स्मारयतु। केवलं कच् प्रकरणस्य कच् प्रत्ययस्य यानि सूत्राणि सन्ति आम् तेषामेव एकवारम् अनुवर्तयामः। तस्मात् अनन्तरं प्रतिकक्षायां यदि कुर्मः तत् प्रत्येकस्मिन् कक्षायां कुर्मः तर्हि तु सम्यक् भवति इति मम चिन्तनम् अवश्यम् अस्ति। अवश्यम् अवश्यं करिष्यामि, निश्चयेन करिष्यामि। वदति लक्ष्मण महोदय किमपि वदति वा? महोदयस्य चिन्तनमस्ति वा? सोऽपि सुखी। सम्यक् एव सम्यक् एव। अस्तु अस्तु अस्तु। अस्तु अस्तु महोदय। हा, तर्हि अन्यः प्रश्नः नास्ति चेत् मङ्गलाचरणं कुर्मः। अस्तु। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव श्रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयते तरान् पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य 44 एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमो धन्यवादः महोदय। शुभदिनं। शुभदिनं। धन्यवादः महोदय। शुभ